शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। देवदेव जगन्नाथा पुण्यश्रवणकीर्तना सप्ताहश्रवणं देवा सफलं कुरु सर्वदा। मनोरथो मदीयोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञा सर्वशास्त्रविशारदा एतत्कथाप्रकाशेन मदज्ञानं विनाशय। भवे भवे यदा भक्तिः पादयो तव जायते तदा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभुः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परम्। संसारसागरं मग्ने दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षकृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। जन्माद्यस्य यतोऽन्वयादितरतश्च अर्थेषु अभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। कस्मै येन विभासितोऽयमतुलं ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा। योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यतः तच्छुद्धं विमलं विशोकममृतं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षतां तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। कृष्णाय वासुदेवाय
देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। पीताम्बरं करविराजितशङ्खचक्र कौमोदकीं सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं ऋतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते षष्ठस्कन्धे षष्ठोऽध्यायः। श्रीशुक उवाच ततः प्राचेतसः असिज्ञाम् अनुनीतः स्वयंभुवा षष्ठीं सञ्जनयाम् आस दुहितृः पितृवत्सलाः। दशधर्माय काय इन्दोः दुषट्तृणव दत्तवान् भूताङ्गिरः कुश अश्वेभ्यः द्वे द्वे तार्क्ष्याय च अपराः। नामधेयानि अमूषां त्वं सापत्यानां च मे शृणु यासां प्रसूति प्रसवैः लोका आपूरिताः त्रयः। भानुः लम्बा ककुब्जामिः विश्वा साध्या मरुद्वती वसुर्मुहूर्ता सङ्कल्पा धर्मपत्न्यः सुतान् शृणु। भानोः तु देवर्षभ इन्द्रसेन ततः नृप विद्योत आसीत् लम्बायाः ततः च स्तनयित्नवः। ककुभः सङ्कटः तस्य कीकटः तनयो यतः भुवो दुर्गाणि जामेयः स्वर्गः नन्दिः ततो अभवत्। विश्वे देवाः तु विश्वाय अप्रजांस्तान् प्रचक्षते साध्यः गुणः तु साध्याय अर्थसिद्धिः तु तत्सुतः। मरुत्वान् च जयन्तः च मरुत्वत्यां बभूवतुः जयन्तः वासुदेव अंश उपेन्द्र इति यं विदुः। मुहूर्तिका देवगणा मुहूर्तायाः च जज्ञिरे ये वै फलं प्रयच्छन्ति भूतानां स्वस्वकालजं। सङ्कल्पायाः च सङ्कल्पः कामः सङ्कल्पजः स्मृतः। वसवः अष्टौ वसोः पुत्राः तेषां नामानि मे शृणु। द्रोणः प्राणः ध्रुवः अर्कः अग्निः दोषी वसुः विभावसुः। द्रोण्यस्य अभिमतेः पत्न्या हर्षशोकभयादयः। प्राणस्य ऊर्जस्वती भार्या सह आयुः पुरोजवः। ध्रुवस्य भार्या
धरणिः असूत विविधाः पुरः अर्कस्य वासना भार्या पुत्राः तर्ष आदयः स्मृताः अग्नेः भार्या वसोः धारापुत्रा द्रविणक आदयः स्कन्दः च कृत्तिका पुत्रः ये विशाखादयः ततः दोषस्य शर्वरी पुत्रः शिशुमारः हरेः कला वसोः अङ्गिरसी पुत्रो विश्वकर्मा कृतिपतिः ततः मनुः च अक्षुषः अभूत् विश्वे साध्य मनोः सुताः विभावसोः असूतोष व्युष्टं रोचिषमातपं पञ्चयामः अथ भूतानि येन जाग्रति कर्मसु सरूपासुत भूतस्य भार्या रुद्रांश्च कोटिशः रैवतः अजः भवोः भीमः वाम उग्रः वृषाकपिः अजैकपाद अहिः बुध्न्यः बहुरूपः महान् इति रुद्रस्य पार्षदाः च अन्ये घोरा भूतविनायकाः प्रजापतेः अङ्गिरसः स्वधा पत्नी पितॄनथ अथर्व अङ्गिरसं वेदं पुत्रत्वे च अकरोत् सती कृशाश्वः अर्चिषि भार्यायां धूम्रकेशम् अजीजनत् धृषणायां वेदशिरः देवलं वयुनं मनुं तार्क्ष्यस्य विनता कद्रूः पतङ्गी यामिनी इति च पतङ्गी असूत पतगान् यामिनी शलभान् अथ सुपर्णासूत गरुडं साक्षाद् यज्ञेश वाहनं सूर्यसूतम् अनूरुं च कद्रूः नागान् अनेकशः कृत्तिकादीनि नक्षत्राणि इन्दोः पत्न्यस्तु भारत दक्षशापात् सह अनपत्यः तासु यक्ष्मग्रह अर्दितः पुनः प्रसाद्य तं सोमः कलालेभे क्षये दिताः शृणु नामानि लोकानां मातॄणां शङ्कराणि च अथ कश्यपपत्नीनां यत्प्रसूतम् इदं जगत् अदितिः दितिः धनुः काष्ठा अरिष्ठा सुरसा इला मुनिः क्रोधवशा ताम्रा सुरभिः सरमा तिमिः तिमेः यादो गणा आसन् श्वापदाः सरमासुताः सुरभेः महिषा गावः ये च अन्ये दुषभा नृप ताम्रायाः श्येन गृध्राद्य मुनेः अप्सरसां गणाः दन्दशूक आदयः सर्पा राजन् क्रोधवश आत्मजाः इलाया भूरुहाः सर्वे यातुधानाः च सौरसाः अरिष्ट्याः च गन्धर्वाः काष्ठाया दुषभेतराः सुता धनोः एकषष्टिः तेषां प्राधानिकान् शृणु द्विमूर्धा शम्बरः अरिष्टः हयग्रीवः विभावसुः अयोमुखः शङ्कुशिराः स्वर्भानुः कपिलः अरुणः पुलोमा वृषपर्वा च एकचक्रः अनुतापनः धूम्रकेशः विरूपाक्षः
विप्रचित्तिः च दुर्जयः स्वर्भानोः सुप्रभां कन्याम् उवाह नमुचिः किल वृषपर्वणः तु शर्मिष्ठां ययातिः नाहुषो बली वैश्वानरसुता याः च चतस्रः चारुदर्शनाः उपदानवी हयशिरा पुलोमा कालका तथा उपदानवीं हिरण्याक्षः क्रतुः हयशिरां नृप पुलोमां कालकां च द्वे वैश्वानरसुते तु कः उपयेमे अथ भगवान् कश्यपः ब्रह्मचोदितः पौलोमाः कालकेयाः च दानवा युद्धशालिनः तयोः 60,000 यज्ञघ्नान् ते पितुः पिता जघान स्वर्गतः राजन् एक इन्द्रप्रियङ्करः विप्रचित्तिः सिंहिकायां 100 च एकम् अजीजनत् राहु ज्येष्ठं केतुशतं ग्रहत्वं य उपागतः अथातः श्रूयतां वंशो यः अदितेः अनुपूर्वशः यत्र नारायणः देवः स्व अशेन अवतरद्विभुः विवस्वान् अर्यमा पूषा त्वष्टा अथ सविता भगः धाता विधाता वरुणः मित्रः शक्र उरुक्रमः विवस्वतः श्राद्धदेवं संज्ञासूयत वै मनुं मिथुनं च महाभागा यमं देवं यमीं तथा सैव भूत्वा अथ वडवा नासत्यौ सुषुवे भुवि छाया शनैश्चरं लेभे सावर्णिं च मनुं ततः कन्यां च तपतीं या वै वव्रे संवर्णं पतिम् अर्यम्णः मातृका पत्नी तयोः चर्षणयः सुताः यत्र वै मानुषी जातिः ब्रह्मणा च उपकल्पिता पूषान् अपत्यः पिष्ट आदौ भग्नदन्तः अभवत्पुरा यः असौ दक्षाय कुपितं जहास विवृतद्विजः त्वष्टुः दैत्य अनुजा भार्या रचना नाम कन्यका संनिवेशः तयोः जज्ञे विश्वरूपः च वीर्यवान् तं वव्रिरे सुरगणाः स्वस्त्रियं द्विषताम् अपि विमतेन परित्यक्ता गुरुणा आङ्गिरसेन यत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे षष्ठोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते षष्ठस्कन्धे षष्ठोऽध्यायः। श्रीशुक उवाच ततः प्राचेतसोऽसि ज्ञामनुनीतः स्वयंभुवा षष्ठीं सञ्जनयामास दुहितृः पितृवत्सलाः दशधर्माय कायेन्दोर्द्विषतृणव दत्तवान् भूताङ्गिरकृशाश्वेभ्यो द्वे दार्क्ष्याय चापराः नामधेयान्यमूषां त्वं सापत्यानां च मे शृणु यासां प्रसूतिप्रसवैर्लोका आपूरितास्त्रयः भानुर्लम्ब ककुब्जामिर्विश्वासाध्या मरुत्वती
वसुर्मुहूर्ता सङ्कल्प धर्मपत्न्यः सुतान् शृणु भानोस्तु देवर्षभ इन्द्रसेनस्ततो नृप विद्योत आसील्लम्बायास्ततश्च स्तनयित्नवः ककुभः सङ्कटस्तस्य कीकटस्तनयो यतः भुवो दुर्गाणि जामीयः स्वर्गो नन्दिस्ततोऽभवत् विश्वे देवास्तु विश्वाय अप्रजांस्तान् प्रचक्षते साध्यो गणस्तु साध्याय अर्थसिद्धिस्तु तत्सुतः मरुत्वांश्च जयन्तश्च मरुत्वत्यां बभूवतुः जयन्तो वासुदेवांश उपेन्द्र इति यं विदुः मौहूर्तिका देवगणा मुहूर्तायाश्च जग्निरे ये वै फलं प्रयच्छन्ति भूतानां स्वस्वकालजं सङ्कल्पायाश्च सङ्कल्पः कामः सङ्कल्पजस्मृतः वसवोष्टौ वसोः पुत्रास्तेषां नामानि मे शृणु द्रोणाः प्राणो ध्रुवोऽर्कोऽग्निः दोषो वसुर्विभावसुः द्रोण्यस्याभिमतेः पत्न्या हर्षशोकभयादयः प्राणस्योर्जस्वती भार्या सह आयुः पुरोजवः ध्रुवस्य भार्या धरणीरसूत विविधाः पुरः अर्कस्य वासना भार्या पुत्रास्तर्षादय स्मृताः अग्नेर्भार्या वसोर्धारा पुत्रा द्रविणकादयः स्कन्दश्च कृत्तिका पुत्रो ये विशाखादयस्ततः दोषस्य शर्वरी पुत्रः शिशुमारोहरेः कला वसोरङ्गिरसी पुत्रो विश्वकर्मा कृतिपतिः ततो मनुश्चाक्षुषोऽभूत् विश्वे साध्या मनुःसुताः विभावसोरसूतोषा व्युष्टं रोचिषमातपं पञ्चयामोऽथ भूतानि येन जाग्रति कर्मसु सरूपासूतभूतस्य भार्या रुद्रांश्च कोटिशः रैवतोजो भवो भीमो वाम उग्रो वृषाकपिः अजैकपादहिर्बुध्न्यो बहुरूपो महानिति रुद्रस्य पार्षदाश्चान्ये घोराभूतविनायकाः प्रजापतेरङ्गिरसः स्वधा पत्नी पितॄनथ अथर्वाङ्गिरसं वेदं पुत्रत्वे चाकरोत् सती कृशाश्वोर्चिषि भार्यायां धूम्रकेशमजीजनत् धृषणायां वेदशिरो देवलं वयुनं मनुं तार्क्ष्यस्य विनता कद्रूः पतङ्गी यामिनीति च पतङ्ग्यसूतपतगान् यामिनीशलभानथ सुपर्णासूतगरुडं साक्षाद्यज्ञेशवाहनं सूर्यसूतमनूरुं च कद्रूर्नागाननेकशः कृत्तिकादीनि नक्षत्राणीन्दोः पत्न्यस्तु भारत दक्षशापात् सोनपत्यस्तासु यक्ष्मग्रहार्दितः पुनः प्रसाद्यतं सोमः कलालेभेक्षयेदिताः शृणु नामानि लोकानां मातॄणां शङ्कराणि च अथ कश्यपपत्नीनां यत्प्रसूतम् इदं जगत् अदितिर्दितिर्दनुकाष्ठा अरिष्ठा सुरसायिला मुनिक्रोधवशाताम्रा सुरभिः सरमातिमिः तिमेर्यादो गणा आसन् श्वापदाः सरमासुताः
सुरभेर्महिषा गावो ये चान्ये द्विषभा नृप ताम्रायाश्येन गृध्राद्य मुनेरप्सरसां गणाः दन्तशूकादयः सर्पा राजन् क्रोधवशात्मजाः इलाया भूरुहाः सर्वे यातु धानाश्च सौरसाः अरिष्टायाश्च गन्धर्वाः काष्ठाया द्विषभेतराः सुता धनुरेकषष्टिस्तेषां प्राधानिकान् शृणु द्विमूर्धा शम्बरोरिष्टो हयग्रीवो विभावसुः अयोमुखः शङ्कुशिराः स्वर्भानुः कपिलोरुणः पुलोमा वृषपर्वा च एकचक्रोऽनुतापनः धूम्रकेशो विरूपाक्षो विप्रचित्तिश्च दुर्जयः स्वर्भानोः सुप्रभां कन्यामुवाहनमुचिक्किल वृषपर्वणस्तु शर्मिष्ठां ययातिर्नाहुषो बली वैश्वानरसुतायाश्च चतस्रश्चारुदर्शनाः उपदानवी हयशिरा पुलोमा कालका तथा उपदानवीं हिरण्याक्षः क्रतुर्हयशिरां नृप पुलोमां कालकां च द्वे वैश्वानरसुतेतुकः उपयेमेथ भगवान् कश्यपो ब्रह्मचोदितः पौलोमा कालकेयाश्च दानवा युद्धशालिनः तयोः षष्टिसहस्राणि यज्ञघ्नांस्ते पितुः पिता जघान स्वर्गतो राजन्नेक इन्द्रप्रियङ्करः विप्रचित्तिः सिंहिकायां शतं चैकमजीजनत् राहुज्येष्ठं केतुशतं ग्रहत्वं य उपागतः अथातः श्रूयतां वंशो योदितेरनुपूर्वशः यत्र नारायणो देवः स्वांशेनावतरद्विभुः विवस्वानर्यमापूषा त्वष्टाथ सविता भगः धाता विधाता वरुणो मित्रः शक्र उरुक्रमः विवस्वतः श्राद्धदेवं संज्ञासूयत वैमनुं मिथुनं च महाभाग यमं देवं यमीं तथा सैव भूत्वाथ वडवा नासत्यौ सुषुवे भुवि छायाशनैश्चरं लेभे सावर्णिं च मनुं ततः कन्यां च तपतीं या वै वव्रे संवरणं पतिम् अर्यं नो मातृका पत्नी तयोश्चर्षणयः सुताः यत्र वै मानुषी जातिर्ब्रह्मणा चोपकल्पिता पूषानपत्यस्पृष्टादो भग्नदन्तो भवत्पुरा योऽसौ दक्षाय कुपितं जहास विवृतद्विजः त्वष्टुर्दैत्यानुजा भार्या रचना नाम कन्यका सन्निवेशस्तयोर्जज्ञे विश्वरूपश्च वीर्यवान् तं वव्रिरे सुरगणाः स्वस्त्रियं द्विषतामपि विमतेन परित्यक्ता गुरुणाङ्गिरसेन यत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे षष्ठोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।